चिन्ताच मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रदुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन गिरयश्च मे पर्वताश्च मे सकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे ओदधयश्च मे कृष्णभक्षञ्च मे कृष्णभक्षञ्च मे ग्राम्याश्च मे पशवारण्यतुभाय निषङ्गिणे स्तेनानाम् पदये नमो नमो निषङ्गिण इषु धिमते तस्कराणाम् पदये नमो नमो वञ्जते पदये नमो नमो निषा तासामीशानो भगवः पराचीनामुखाकृधे सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् येषाम् सहस्रयोजने वधन्वानि तन्वसि अस्मादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः साध्यमुदा जहार चक्रः प्रभिद्वान् प्रतिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अजनाय तस्य त्वष्टाविदधद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्धम् तपसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् प्रीतीनाम् पदमिच्छन्ति मेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचम् ब्राह्मम् जनयन्तः तस्मैवम् ब्राह्मणो विद्यात् तस्य देवा असनुवशे स्त्रीश्च